हरः ॐ द्रापे अन्धसस्पते दरिद्रं नीललोहित एषां पुरुषाणामेषां पशूनां भेर्मारो मो एषां किञ्चनाममत या ते रुद्र शिवा तनुः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृड जीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः श्रमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनोमयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छं च योश्च मनुराय जे पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितम् मानो वधीः पितरं मोत मातरं प्रियमानस्तनुवः रुद्ररीरिषः मानस्तोके तनये मानायुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधि हविष्मन्तो नमसा विधेमते आराते गोघ्न उत पुरुषघ्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु रक्षा च नो अधि च देव ब्रूह्यदा च नः शर्म यच्च द्विबर्हाः स्तुहि श्रुतं गर्तसदं युवानं मृगं न भीममुपहत्नुमुग्रम् मृडा जरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तनुष्वं मीढ्वस्तोकाय तनयाय मृडया मीढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्षायुधं निधाय कृत्तिं वसान आचरं पिनाकं बिभ्रदागहि विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतये अन्यमस्मन् निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि इति दशमोऽनुवाकः।